शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननम् अहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सर्वपीडानिवर्त्यर्थं भक्तिरुत्पत्तिवृद्धये नारायणीयं सर्वस्वं दत्तं विष्णुस्तव प्रियं येन नारायणाख्येन भूसुरश्रेष्ठयोगिना तं नमामि कृपापूर्णं विष्णुप्रीत्यै पुनः पुनः। ॐ पीताम्बरं करविराजित शङ्खचक्र कौमोदकी सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशम् अनिशं हृदि भावयामि। ॐ श्रीकृष्णाय नमः। श्रीनारायणीयं श्रीमद्भागवत सारभूत भक्तिप्रधान श्री गुरुवातपुरीश स्तोत्र रत्नम्। फस्ट् दशकं। सान्द्रानन्दा अवबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावत् भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्यवस्तुनि अपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद् वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशम् एवाश्रयामः। सत्वं यत्तत् पराभ्याम् अपरिकलनतो निर्मलं येन तावत् भूतैः भूतेन्द्रियैः ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्। तत् स्वच्छत्वात् यत् आच्छादित परसुख चिद्गर्भ निर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते। निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्नीलानेक मुक्तावळि सुभगतमे निर्मल ब्रह्मसिन्धौ। कल्लोल उल्लासतुल्यं खलु विमलतरं सत्त्वम् आहुः तदात्मा कस्मात् नो
निष्कलस्त्वं सकल इति वचः त्वत्कलास्येव भूमा निर्व्यापारो अपि निष्कारणम् अज भजसे यत्क्रियाम् ईक्षणाख्याम् तेनैवोदेति लीना प्रकृति असति कल्पापि कल्पादिकाले तस्याः संशुद्धमंशं कमपि तम् अतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिमा विभवाकुण्ठ वैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधर ललितकलायावळीकेलिकारं लावण्यस्य एकसारं सुकृति जनदृशां पूर्णपुण्यावतारम् लक्ष्मी निःशङ्कलीला निलयनम् अमृतस्यन्द सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टा ते सृष्टिचेष्टा बहुदरभव खेदावहा जीवभाजाम् इत्येवं पूर्वम् आलोचितम् अजित मया न एवम् अद्याभिजाने नो चेञ्जीवाः कथं वा मधुरतरमिदं त्वत्पपुषित् रसार्द्रं नेत्रैः श्रोत्रैः च पीत्वा परमरस सुधाम्बोधि पूरेरमेर नम्राणां सन्निधत्ते सततमपि पुरयः तैः अनभ्यर्थितान् अपि अर्थान् कामान् अजस्रं वितरति परमानन्दसान्द्रं गतिं च इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाटी द्रुमम् अभिलषति व्यर्थम् अर्थिव्रजो अयम् कारुण्यात् कामम् अन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्यात् ईशते अन्ये जगति परजने स्वात्मनो अपि ईश्वरस्त्वं त्वयि उच्चैरारमन्ति प्रतिपदमधुरे चेतनाः स्फीतभाग्याः त्वं च आत्मा राम एव इति अतुल गुणगणाधार शौर्ये नमस्ते ऐश्वर्यं शङ्करादीश्वर विनयमनं विश्वतेजो हराणां तेजः संहारि वीर्यं विमलम् अपि येषो निःस्पृहैः चो उपगीतम् अङ्गासङ्गा सदा श्री अखिल विदसि न क्वापि ते सङ्गवार्ता तत् वातागारवासिन् मुरहर भगवत् शब्द मुख्याश्रयोऽसि।